జాతకరీత్యా శని నీచస్థితిలో ఉన్నను సత్ఫలితములు పొందుట కొరకు శ్రీ శని అష్టోత్తర శతనామావళి నీలాంజన సమాభాసం రవిపుత్రం యమగ్రజం తం నమామి శనైశ్చరం ఓం శనైరాయ నమ శాంతయ నమ ॐ सर्वाभीष्टप्रदायिने नमः ॐ शरण्याय नमः ॐ वरेण्याय नमः ॐ सर्वेशाय नमः ॐ सौम्याय नमः ॐ सुरव्याय नमः ॐ सुरलोकविहारिणे नमः ॐ सुकासनोविष्टाय नमः ॐ सुन्दराय नमः ॐ गणाय नमः ॐ गणरूपाय नमः ॐ गणाभरणधारिणे नमः ॐ गणसारविलेपनाय नमः ॐ कज्योताय नमः ॐ मन्दाय नमः ॐ मन्दचेष्टाय नमः ॐ महनीयगुणात्मने नमः ॐ मत्स्यपावनपादाय नमः ॐ महेशाय नमः ॐ छायापुत्राय नमः ॐ शर्वाय नमः ॐ शरतूनीरदारिणे नमः ॐ चरस्थिरस्वभावाय नमः ॐ चञ्चलाय नमः ॐ नीलवर्णाय नमः ॐ नित्याय नमः ॐ नीलाञ्जननिभाय नमः ॐ नीलाम्बरविभूषाय नमः ॐ निश्चलाय नमः ॐ वेद्याय नमः ॐ विधिरूपाय नमः ॐ विरोदाधारभूमये नमः ं वेदास्पदस्वभावाय नमः वं वज्रदेहाय नमः वो वैराग्यदाय नमः वो वीराय नमः वों वीतरोगभयाय नमः वों विपत्परम्परेशाय नमः वों विश्वभञ्जाय नमः वं रुद्रवाहाय नमः ॐ गूढाय नमः ॐ कूर्माङ्गाय नमः ॐ कुरूपिणे नमः ॐ कुत्सिताय नमः ॐ गुणाड्याय नमः ॐ गोचराय नमः ॐ अविद्यामूलनाशाय नमः ॐ विद्याविद्यास्वरूपिणे नमः ॐ आयुष्यकारणाय नमः ॐ आपदुदत्त्रे नमः ॐ विष्णुभक्ताय नमः ॐ वसिने नमः ॐ विविधागमवेदिने नमः ॐ विधिस्तुत्याय नमः ॐ वज्याय नमः ॐ विरूपाक्षाय नमः ॐ वरिष्ठाय नमः ॐ गरिष्ठाय नमः ॐ वज्राङ्कुशधराय नमः ॐ वरदाय नमः ॐ अभयहस्ताय नमः ॐ वामनाय नमः वों ज्येष्ठपत्नीसमेताय नमः ॐ श्रेष्ठाय नमः ॐ अमितभाषिणे नमः ॐ कप्तौ गणाशकाय नमः ॐ आर्यपुष्टिदाय नमः वों स्तुत्याय नमः वं स्तोत्रगम्याय नमः वों भक्तिवस्याय नमः वों भानवे नमः वों भानुपुत्राय नमः वों भव्याय नमः ॐ पावनाय नमः ओं धनुर्मण्डलसंस्थाय नमः वो धनराय नमः वों धनुष्मते नमः वो तनुप्रकाशदेहाय नमः वों तामसाय नमः वो अशेषजनव्याय नमः वों विशेषफलदायिने नमः वों वशीकृतजनेशाय नमः वों पशूनां पतये नमः ॐ केचराय नमः ॐ कगेशाय नमः ॐ गणनीलाम्बराय नमः ॐ काठिन्यमानसाय नमः ॐ आर्यगणस्तुत्याय नमः ॐ नीलच्छत्राय नमः ॐ नित्याय नमः ॐ निर्गुणाय नमः ॐ गुणात्मने नमः ॐ निरामयाय नमः ॐ निञ्जाय नमः ॐ वन्दनीयाय नमः ॐ धीराय नमः ॐ दिव्यदेहाय नमः ॐ दीनातिहरणाय नमः ॐ दैन्यनाशकराय नमः ॐ आर्यजनगण्याय नमः ॐ क्रूराय नमः ॐ क्रूरचेष्टाय नमः ॐ कामक्रोधकराय नमः ॐ कलत्रपुत्रशत्रुत्वकारणाय नमः ॐ परिपोषितभक्ताय नमः ॐ परबीतिहराय नमः ॐ भक्तसङ्गमनोभीष्टफलदाय नमः